रुद्राय स्वाहा ओम नमः शिवाय च प्रवाहयाय च नमः विश्वामिसेनाय च क्षयराय च नमः कपदिने च पुलस्ताय च नमः रुद्राय च प्रभुत्याय च नमः ओम रुद्राय स्वाहा ओम रुद्राय च घोषाय च नमः सर्वाय च वीर्याय च नमः हृदयाय च निमित्याय च नमः कात्याय च गौरष्ठाय च नमः रुद्राय स्वाहा ओम सुजाय च हर्याय च नमः भगवाय च सरस्याय च नमो लोभ्याय च लोभ्याय च नमः उत्पाय च सर्वाय च नमः रुद्राय स्वाहा कायाय च कोरसनाय च नमः दुर्गाराय च विकृते च नमः विकृते च प्रकीर्ते च नमः कृतोधनुष्टं च नमो नमो महावीरेभ्यो देवानागो मृतेभ्यो नमो विचिर्वतेभ्यो नमो विचिर्वतेभ्यो नमः आनिरथेभ्यो रुद्राय स्वाहा द्रावे अन्नसुपदे तरिधनील लोहिता साम्प्रदानां मेघा पशो मारो मंचन